ॐ नमो भगवते वासुदेवाय। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यदोन्वदातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदायगादिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि। धर्मप्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवतं भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिः सक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुदामृतद्रवसंयुधं पिबद भागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रप्रचण्डमनुपेतमपेतकृत्यं द्वैपायनो विरककादरः जुगाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वबोधहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसागरमेघम् अध्यात्मदीपम् अतिथितीर्षदां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा रुद्रमरुदस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोऽभिनशदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदाम्बुरधो मम। भूतेर्महद्भिर्य इमा पुरो विभुः निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् वजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अद त्रयोविंशतितमोऽध्यायः। मैत्रेय उवाच पितृभ्यां प्रस्थिते साध्वी पदीमिङ्गितकोविदा नित्यं पर्यचरत्प्रीत्या भवानीव भवं प्रभुं विश्रम्भेणात्मशौचेन गौरवेण दमेन च शुश्रूषया सौहृदेन वाचा मधुरया च भोः विसृज्य कामं दम्भं च द्वेषं लोभमकं मदम् अप्रमत्तोद्यदा नित्यं तेजीया समतोषयत् स वै देवर्षिवर्यस्तां मानवीं समनुव्रतां दैवाद्गरीयस प्रत्युर्याशासानां महाशिषः कालेन भूयसा क्षामां कर्षितां व्रतचर्यया प्रेमगद्गदया वाचा पीडितकृपया ब्रवीत्। कर्दम उवाच तुष्टोऽहमद्य तव मानविमानदायाः शुश्रूषया परमया परया च भक्त्यां यो देहि नामयमतीव सुहृद्वसेहो नावेक्षितः समुचितशभिदुं मदर्थे ये मे स्वधर्मनिरतस्य तपः समाधि विद्यात्मयोगविजिता भगवत्प्रसादा तानेव ते मदनुसेवनवा सेवनया वरुद्धान् दृष्टिं प्रपश्य वितराम्य भयानकोशोकान् अन्ये पुनर्भगवतो ब्रुव उद्विजृम्भ विजृम्भिषतार्तरजना किमुरुक्रमस्य सिद्धासि भुक्ष्व विभवानिजधर्मदोहा निम्बाद्व्यानरैर्दुरधिकान् नृपविक्रियाभिः एवं ब्रुवाणम् अबला किल योगमाया
विद्याविचक्षणमवेक्ष गदाधिरासील् सम्प्रश्रय प्रणय विह्वलया गिरीशत् व्रीडावलोकविलसद्दसिदाननाः देवहूतिरुवाच राधं वदद्विजवृषैतदमोघयोग आयाधिपे त्वयि विभो ददवैमि भर्ताः यस्ते व्यदायि समयः सकृदङ्गसङ्गो भूयाद्गरीयसि गुणप्रसवः सतीनां तत्रेधिकृत्यमुपशिक्ष यदोपदेशं येनैष मे कर्षितोतिथिरं सयात्मा सिद्ध्येदते कृतमनो भवदर्शिताय दीनस्तदीश भवनं सदृशं विचक्ष्व मैत्रेय उवाच प्रियाया प्रियमन्विच्छन् कर्दमो योगमासिदः विमानं कामगं शक्त तर्ह्येवा विरचीकरत् सर्वकामदुःखं दिव्यं सर्वरत्नसमन्वितं सर्वर्ध्युत्पजयोदर्घं मणिस्तम्भैरशुभकृतं दिव्योपकरणोपेतं सर्वकालसुखावहं पट्टिकाभिपदाकाभिर्विचित्राभिरलङ्कृतं स्रग्भिर्विचित्रमाल्याभिर्मञ्जुषिञ्जङ्घ्रिभिः दुकूलक्षौमकौशेयैर्नानावस्थैर्विराजितम् उपर्युपरि विन्यस्तन् निलयेषु पृथक् पृथक् क्षिप्तैकशिपुविपकान्दं पर्यङ्गव्यजनासनैः तत्र तत्र विनिक्षिप्त नानाशिल्पोपशोभितं महामकरस्थल्या जुष्टं विद्रुमवेदिभिः द्वासु विद्रुमदेहल्या भादं वज्रकपाडवत् शिकण्ठेष्वीन्द्रनीलेषु हेमकुम्भैरधिश्रितं चक्षुष्मत्पद्मरागाग्यैर्वज्रभित्तिषु निर्मितैः जुष्टं विचित्रवैतान्यैर्महाहैर्हेमैतोरणैः हंसपारावदव्रातैर्तत्र तत्र निकूचितं कृत्रिमान् मन्यमानै स्वान् अधिदुर्याह्यादिरुह्यः च विहारस्थानविश्रामं सवेश प्राङ्गणाचिरैः यदोपजोषं रचितैर्विस्मापनविमात्मनः ईदृग्गृहं तत्पश्यन्तं नादिप्रीतेन चेतसा सर्वभूताशया विघ्न प्रावोचत्कर्दमस्वयं निमज्यास्मिन् हृदे भीरु विमानमिददामारुहः इदं शुक्लकृतं तीर्थम् आशिषां व्यापकं नृणां सा तद्भक्तु समादाय भजकुवलये क्षणा सरजं बिभ्रदी वासो वेणीभूतश्च मूर्धजान् अङ्गं च मलभङ्गेन संचन्नं शबलस्तनम् आविवेश सरस्वत्या सरशिवज्जलाशयम् सान्दसरसी वेश्मस्था शदानी दशकन्यगाः सर्वा किशोरवयसो ददर्शोऽल्पलगन्धयः तां दृष्ट्वा सहसोत्थाय प्रोचुप्राञ्जलय स्त्रियः वयं कर्म करीस्तुभ्यं शादिनः करवाम किं स्नानेन तां महार्घेण स्नापयित्वा मनस्विनीं दुकूले निर्मले नूत्ने ददुरेस्य च मानदाः भूषणानि परार्ध्यानि वरीयां सिद्ध्युमन्ति च अन्यं सर्वगुणोपेतं पानं चैवामृदासवम् अधादर्शे स्वामात्मानं स्रग्विणं विरजाम्बरं विरजं कृतस्वस्त्ययनं कन्याभिर्बहुमानिदं स्नादं कृतशिरस्नानं सर्वाभरणभूषितं निष्कग्रीवं वलयिनं कूजत्काञ्चननूपुरं श्रोणैरध्यस्तया काञ्ज्या काञ्जन्या बहुरत्नया हारेण च महार्घेण रुजकेन च भूषितं सुददा सुभ्रुवाश्लश्न स्निग्धापाङ्गेन चक्षुषा पद्मकोशस्पृदा नीलैरळकैश्च लसन्मुखं यदा सस्मार ऋषभ ऋषीणां वदयिदं पदिं तत्र चास्ते सहस्त्रीभिर्रत्यात्रे च प्रसापतिः भर्तुः पुरस्तदात्मानं स्त्रीसहस्रवर्धं तदा निशाम्यत्तद्योगगतिं संशयं प्रद्यपत्यद सदां कृतमलस्नानां विभ्राजन्तीम् अपर्वगवत् आत्मनो बिभ्रतीं रूपं संवीतरुचिरस्तनीं विद्याधरी सहस्रेण सेव्यमानां सुवाससं जातभावो विमानं तदा रोहया मदिमित्रहन्
तस्मिन्नल्लुप्तमहिमा प्रिययानुरक्तो विद्याधरी विरूपचीर्णवपूर्विमाने बिभ्राज उत्ककजुगमद्गणवानपि च स्ताराभिरावृत इवोडुमपतिर्नभस्तः तेनाष्टलोकपविहारकुजालरेन्द्र द्रोणीष्वनङ्गः सकमारुदसौभगासु सिद्धैर्नन्नुदोद्युदुन पादशिवस्वनाशु रेमे चिरं धनवल्लभलालवरूधि वैशम्भगे सुरसेन नन्देन पुष्पभद्रगे मनस्मानसे चैत्ररध्ये च सरे मे रामयारदक व्राजिष्णुना कामकेन महीयसा वैमानिकानत्यशेत चरं लोकान् यथा निलक किं दुरापादनं तेषां पुंसामुद्दाम चेतसां यैराश्रितस्तीर्थपद चरणो व्यसनान्यततयः प्रेक्षयित्वा भुवो गोलं पत्न्यैयावान् स्वसंस्थया बह्वाश्चर्यं महायोगी स्वाश्रमायन्यवर्तत विभज्य नवदात्मानं मानवीं सुरतोत्सुकां रामां निरमयन् रेमे वर्षपुगान् मुहूर्तवत् तस्मिन् विमान उत्कृष्टां शय्यां रदिकरीं श्रितां न चाबुध्यदतं कालं पत्यापीच्येन सङ्गदाम् एवं योगानुभावेन दम्पत्योरममाणयोः शतं व्यतीयुः शरदः कामलालस्योर्मगाग तस्यामदातत्तेरेतस्तां भावयन्नात्मनात्मविद् नोदाविदाय रूपं स्वं सर्वसङ्कल्पविद्विभुः अधः सा सुषुवे सद्यो देवहूतिस्त्रियप्रजाः सर्वास्ताचारु सर्वाङ्ग्यो लोकितोल्पलगन्धयः पदिं सा प्रव्रजिन्यन्दं तदा लाक्षोषधी सदी स्मयमानो विक्लवेन हृदयेन विदूयदा लिखन्त्यदो मुखी भूमिं पदानकमणिश्रियाम् उवाच ललितां वाचं निरुद्याश्रक्कलां शनैः देवहूतिरुवाच सर्वं तद्भगवान् मह्यमुपोवाकप्रतिश्रुतम् अदापि मे प्रपन्नाय अभयं दातुमर्हसि ब्रह्मन् दुःखित्यभिस्तुभ्यं विमृग्यापदयः समाः कश्चित् स्याम्ने विशोकाय त्वयि प्रव्रजिदेवनम् एतावतालं कालेन व्यधिक्रान्तेन मे प्रभो इन्द्रियार्थप्रसङ्गेन परित्यक्तः परात्मनः इन्द्रियार्थेषु सज्जन्त्य प्रसङ्गत्वयि मे कृतः अजानन्द्यः परं भावं तथाप्यस्त्वभयाय मे सङ्गो यः संसृतेर्हेतुरस्वस्तु विहितो धिया स एव साधुषु कृतोऽसि निस्सङ्गत्वाय कल्पते नेकयल्कर्मधर्माय न विरागाय कल्पते न तीर्थपदसेवायै जीवन्न विमृदो हि सः साहं भगवतो नूनं वञ्चिता मायया दृढं यत्त्वां विमुक्तिदं प्राप्य न मुमुक्षेय बन्धनात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने त्रयोविंशतितमोऽध्यायः श्रीकरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।